श्रीकालभैरवस्तुतिः। देवा ऊचुः। नमस्ते कालनाथाय नमस्ते कालरूपिणे नमो भीमाय चोग्राय नमस्ते शूलपाणये नमस्ते कालकण्ठाय नमस्ते कालभक्षक नमो दिगम्बरानन्त नमः परमपुरुष नमो विश्वात्मक श्रीमन् नमो विश्वैकजीवन नमस्तेस्तु सहस्राक्ष सहस्रकरते नमः सहस्रचरणामेय नमस्ते भैरव प्रभो नमस्ते रुद्र रुद्रात्मन् नमस्ते रुद्र संभव नमस्ते शंभवानंद नमस्ते भूतभावना नमस्ते सर्वलोकेश सर्वाधारामरार्चित नमस्ते दिक्स्वरूपाय नमस्ते भूस्वरूपिणे नमस्ते सूर्यरूपाय चंद्ररूपाय ते नमः नमस्ते ग्रहरूपाय रूपातीताय ते नमः नमः सकल कल्याण भाजनायामृतात्मने नमः परमवीराय नमः परशुधारिणे नमो डमरुहस्ताय नमः खट्वङ्गधारिणे नमो अनन्तगुणाधार नमो अनन्तस्वरूपिणे नमो विभूति कवच व्योमकेश नमोऽस्तु ते नमस्त्रिशूलहस्ताय नमस्ते मुण्डमालिने नमः प्रेतासनासीन जपावर्ण नमोऽस्तु ते नमो ब्रह्मण्यरूपाय विधिनाशकृते नमः अशैव शैलवज्राय शिवद्रोहे विनाशक शिवभक्तप्रिया श्रीमन् नमः श्रीकालभैरवम् शरण्यमूर्ते सर्वात्मन् नमस्ते भक्तवत्सल शिवनेत्रानल श्रीमन् नमस्ते शिवपूजक नमो रक्ताम्बर श्रीमन् नमस्ते रक्तचन्दन नमस्ते रक्तकेशाय नमस्ते रक्तबाहवे नमस्ते रक्तभालाय नमो रक्तनखायते निर्विकार निरेहेश निरंजन निराशय निरुपद्रव निर्द्वन्द्व निरामय निरंजन व्यालोपवेतिन्नुग्रात्मन् महाप्रलय कारण अनेक सोम सूर्याग्नि गणाकार नमोऽस्तु ते। इति शिवरहस्यान्तर्गते कालभैरवस्तुतिः सम्पूर्णा।